तां धर्मत्याणं शम्भोः प्रणमामि परां शिवां पंचाश्रवतनोद्बोधान् पंचतत्त्वादिनायकान् पंचप्रमयनामे पंचाचार्यान् जगद्गुरान् नमः सदसे नमः सहसत्पतये नमः सखीनां गुरुगणां चक्षुषे नमो दिवे नमः पृथिवे सप्रसवामि गोपाय ये च सप्यासपासदाः राजेन्द्रय वदकुरोसरामायुरपासदान् सर्वेभ्यो भक्तमहेश्वरति नमः रागमार्गं तदेवानां गमनार्थं दत्ताम् सर्वे घण्टारं भक्त्या देवतामालाञ्छनं घण्टामूले तथा देवे वेद्विश्वमूलके वसवशूलमग्रस्तात् सर्वशङ्कराः ये घण्टाननं कृत्वा ॐ शिवशिवशम्भोराज्ञाय प्रवर्तमानश्चाद्यब्रह्मणो दध्यप्रार्थे श्वेतवरः कल्पे वयसुतमन्वन्तरे कलियुगे प्रथमपादे जम्बुद्वीपे भरतवर्षे भरतखण्डे मेरोदकिङ्भागे देशे लश्या पश्चिमदेशे कर्णाटकदेशे व्यावहारिक चान्द्रमानेन शालेवाहंसिके प्रभवादे